श्रीमद् रामायणे सुन्दरकाण्डे षट्षष्टितमः सर्गः। एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा प्ररुरोध स लक्ष्मणः। तं तु दृष्ट्वा मणिश्रेष्ठं राघवशोककर्षितः नेत्राभ्याम् अश्रुपूर्णाभ्यां सुग्रीवम् इदमब्रवीत्। यथैव धेनुस्रवति स्नेहात् वत्सस्य वत्सला तथा ममापि हृदयं मणिरत्नस्य दर्शनात्। मणिरत्नम् इदं दत्तं वैदेह्यात् श्वशुरेण मे वधूकाले यथा बद्धम् अधिकं मूर्ध्नि शोभते। अयं हि जलसम्भूतो मणिः सज्जनपूजितः यज्ञे परमतुष्टेन दत्तशक्रेण धीमता। इमं दृष्ट्वा मणिश्रेष्ठं यथा तस्य दर्शनम् अद्यास्म्यवगतः सौम्य वैदेहस्य तथा विभोः। अयं हि शोभते तस्याः प्रियाया मूर्ध्नि मे मणिः। अद्यास्य दर्शनेनाहं प्राप्तां तामिव चिन्तये। किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः। पिपासुमिव तोयेन सिञ्चन्ति वाक्यवारिणा। इतस्तु किं दुःखतरं यदिमं वारिसम्भवम्। मणिं पश्यामि सौमित्रे वैदेहीम् आगतं विना। चिरं जीवति वैदेही यदि मां धरिष्यति। न जीवेयं क्षणमपि विना ताम् असिते क्षणां। नयमामभितं देशं यत्र दृष्टा मम प्रिया। न तिष्ठेयं क्षणमपि प्रवृत्तिम् उपलभ्य च। कथं सा मम शुश्रोणी भीरुभीरुः सती सदा। भयावहानां घोराणां मध्ये तिष्ठति रक्षसा। शारदस्तिमिरोन्मुक्तो नूनं चन्द्रैवाम्बुदैः। आवृतं वदनं तस्य न विराजति राक्षसैः। किमाह सीता हनुमन् तत्त्वदः कथयात्यमे। एतेन खलु जीविष्ये भेषजेनातुरो यथा। मधुरालापा किमाह मम भामिनी। मद्विहीनावरारोहा हनुमन् कथयस्व मे। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे षट्षष्टितमः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।